पंचदश सर्गः सुमन्त्रप्रेषणम् ते तु तां रजनीमुष्य ब्राह्मणा वेदपारगाः उपतस्थुरुपस्थातुं सभां राजपुरोहिताः अमात्या बलमुख्याश्च मुख्या मे निगमस्य च राघवस्याभिषेकार्थे प्रीयमाणस्तु सङ्गताः उदिते विमले सूर्ये पुष्ये चाभ्यगते हनि लग्ने कर्कटके प्राप्ते चन्द्रे रामस्य च स्थिते अभिषेकाय रामस्य द्विजेन्द्रैरुपकल्पितं काञ्चनाजलकुम्भाश्च भद्रपीठं स्वलङ्कृतं रथश्च सम्यगास्तीर्णो भास्वता व्याघ्रचर्मणा गङ्गायमुनयोः पुण्यात् सङ्गमादाहृतञ्जलं याश्चान्याः सरितः पुण्याः ह्रदाः कूपाः सरांसि च प्राग्वाहाश्चोर्ध्ववाहाश्च तिर्यग्वाहाः समाहिताः ताभ्यश्चैवाहृतन्तोऽयं समुद्रेभ्यश्च सर्वशः सलाजाक्षीरभश्चिन्ना घटाः काञ्चनराजताः पद्मोत्पलयुता भान्ति पूर्णाः परमवारिणा क्षौद्रं दधति घृतं लाजादर्भाः सुमनसः पयः वैश्याश्चैव शुभाचाराः सर्वाभरणभूषिताः चन्द्रांशु विकचप्रख्यं काञ्चनं रत्नभूषितं सज्जन् तिष्ठति रामस्य वालव्यजनमुत्तमं चन्द्रमण्डलसङ्काशमातपत्रं च पाण्डरं सज्जन् द्युतिकरं श्रीमदभिषेकपुरस्कृतं पाण्डरश्च वृषः सज्जः पाण्डरोश्वश्च सुस्थितः प्रसृतश्च गतः श्रीमानोपवाह्यः प्रतीक्षते अष्टौ च कन्यामाङ्गल्याः सर्वाभरणभूषिताः वादित्राणि च सर्वाणि वन्दिन्यश्च तथा परे इक्ष्वाकूणां यथा राज्ये सम्भ्रियेताभिषेचनं तथा जातीयमादाय राजपुत्राभिषेचनं ते राजवचनात्तत्र समवेता महीपतिम् अपश्यन्तो ब्रुवन् को नु प्राज्ञो नः प्रतिवेदयेत् न पश्यामश्च राजानमुदितश्च दिवाकरः यौवराज्याभिषेकश्च सज्जो रामस्य धीमतः इति तेषु ब्रुवाणेषु सार्वभौमान् महीपतीन् अब्रवीत्तानिदं सर्वान् सुमन्त्रो राजसत्कृतः रामर्याज्ञो नियोगेन त्वरया प्रस्थितोऽस्म्यहं पूज्या राज्ञो भवन्तस्तु रामस्य च विशेषतः अहं पृच्छामि वचनात् सुखमायुष्यमतामहं राज्ञः सम्प्रति बुद्ध्यस्व यच्छागमनकारणम् इत्युक्त्वान्तःपुरद्वारमाजगाम पुराणवित् सदासक्तं च तत्त्वेष्म सुमन्त्रः प्रविवेशः तुष्टावास्य तदा वंशं प्रविश्य च विशाम्पतेः शयनीय नरेन्द्रस्य तदा साध्यव्यतिष्ठता सोत्यासाद्यतु तद्वेष्म तिरस्करणिमन्तरा आशेभिर्गुणयुक्ताभिरभितुष्टावराघवं सोमसूर्यो च काकुत्स्थः शिववैश्रवणादपि वरुणश्चाग्निरिन्द्रश्च विजयं प्रदिशन्तु ते कथा भगवती रात्रिः कृतं कृत्यमिदं तव बुद्ध्यस्व नृपशार्दूलकुरु कार्यमनन्तरं ब्राह्मणा बलमुख्याश्च नैगमाश्च गता नृपा दर्शनन्तेऽभिकाङ्क्षन्ते प्रतिबुध्यस्व राघव स्तुवन्तं तदा सूतं सुमन्त्रं मन्त्रकोविदं प्रतिबुध्य ततो राजा इदं वचनमब्रवीत् राममानयसूतेति यदस्याभिहितोऽनया किमिदं कारणं येन ममाज्ञापतिहन्यते न चैव सम्प्रसुप्तोऽहं मानयेहाशु राघवम् इति राजा दशरथः सूतं तत्रान्वशात् पुनः स राजवचनश्रुत्वा शिरसा प्रतिपूज्यतं निर्जगाम नृपावासान्मन्यमानः प्रियं महत् प्रपन्नो राजमार्गं च पताकध्वजयुशोभितं रिट्टः प्रमुदितः सूतो जगामाशु विलोकयन् ससूतस्तत्र शुश्राव रामाधिकरणाकथाः अभिषेचनसंयुक्ताः सर्वलोकस्य रिट्टवत् ततो ददर्श रुचिरं कैलासशिखरप्रभं रामवेश्मसुमन्त्रस्थो शक्रवेश्मसमप्रभं महाकवाटसंयुक्तं वितदितकशोभितं काञ्चनप्रतिमैकाग्रं मणिविद्रुमतोरणं शारदाभ्रगनप्रख्यं दीप्तं मेरुगुहोपमं मणिभिर्वरामाल्यानां सुमहद्भिरलङ्कृतं मुक्तामणिभिराकीर्णं चन्दनागुरुधूपितं गन्धान् मनोज्ञान् विसृजद्दार्दुरं शिखरं यथा सारसैश्च मयूरैश्च निनदद्भिर्विराजितं सोकृतेहा मृगाकीर्णं सुकीर्णं भित्तिभिस्तया मनश्चक्षुश्च भूतानामादत्तिग्मतेजसा चन्द्रभास्करसङ्काशं कुबेरभवनोपमं
महेन्द्रधामप्रतिमं नानापक्षिसमाकुलं मेरुशृङ्गसमं सूतो रामवेश्म ददर्शः उपस्थितैः समाकीर्णं जनैरञ्जलिकारिभिः उपदाय समाक्रान्तैस्तथा जानपदैर्जनैः रामाभिषेककुसुमैर्मुखैः समलङ्कृतं महामेघसमप्रख्यमुदग्रं सुविभूषितं नानारत्नसमाकीर्णं कुब्जकैरातकावृतं सवाजयुक्तेन रथेन सारथिः नराकुलं राजकुलं विलोकयन् वरूथिना रामगृहाभिपातिना पुरस्य सर्वस्य मनांसि रञ्जयन् ततः समासाद्य महाधनं महत् प्रहृष्टरोमास बभूव सारथिः मृगैर्मयूरैश्च समाकुलोल्बणं गृहं वरार्हस्य शचीपतेरिव स तत्र कैलासनिभास्वलङ्कृताः प्रविश्य कक्ष्यादस्तिदशालयोपमाः प्रियान्नरान् राममते स्थितान् बहून् अपोह्य शुद्धान्तमुपस्थितो रथी स तत्र शुश्राव च हर्षयुक्ता रामाभिषेकार्थयुता जनानां नरेन्द्रसूनोरभिमङ्गलार्थाः सर्वस्य लोकस्य गिरः प्रसृष्टाः महेन्द्रसद्मप्रतिमन्तुपेश्म रामस्य रम्यं मृगपक्षिजुष्टं ददर्श मेरोरिव शृङ्गमुच्छं विभ्राजमानं प्रभया सुमन्त्रः उपस्थितैरञ्जलिकार्यभिश्च सोपायनैर्जानपदैरनेकैः कोट्या परार्धैश्च विमुक्तयानैः समाकुलं द्वारपथं ददर्श तथो महामेघमहीधरापं प्रभिन्नमत्यङ्कुशमप्रसह्यं रामोपवाह्यं रुचिरं ददर्श शत्रुञ्जयन् नागमुदग्रकायं स्वलङ्कृतान् चाश्वरथान् सकुञ्जरान् अमात्यमुख्यान् शतशश्च वल्लभान् व्यपोह्य सूतः सहितान् समन्ततः समुद्दमन्तः पुरमाविवेश तदद्रिकूटाचलमेघसन्निभं महाविमानोत्तमवेश्मसङ्घवत् अवार्यमाणः प्रविवेश सारथिः प्रभूतरत्नं मकरो यथार्णवम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे सुमन्त्रप्रेषणं नाम 15 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।